भगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः श्रीशालिग्रामस्तोत्रमन्त्रजपे विनियोगः। युधिष्ठिर उवाच श्रीदेवदेव देवेश देवतार्चनमुत्तमम् तत्सर्वम् श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्याम् चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजनविस्तीर्णा महाक्षेत्रवसुन्धरा। शालिग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः। शालिग्रामशिला यत्र यत्र द्वारावती शिला उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृतपापानाम् प्रायश्चित्तम् य इच्छति शालिग्रामशिलावारि पापहारि नमोऽस्तु ते। अकालमृत्युहरणम् सर्वव्याधिविनाशनम् विष्णोः पादोदकम् पीत्वा शिरसा धारयाम्यहम्। शङ्खमध्ये स्थितम् तोयम् भ्रामितम् केशवोपरि अङ्गलग्नम् मनुष्याणाम् ब्रह्महत्यादिकम् दहेत्। स्नानोदकम् पिबेन्नित्यम् चक्राङ्कितशिलोद्भवम् प्रक्षाल्य इति तत्तोयम् ब्रह्महत्याम् व्यपोहति। अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात्। नैवेद्ययुक्ताम् तुलसीम् च मिश्रिताम्